अथ रघुवंशे द्वितीये सर्गे त्रयस्त्रिंशं पद्यम्। तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्त्वं निजगादसिंहः। पदच्छेदः। तम् आर्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितम् आत्मवृत्तौ सिंहोरुसत्त्वं निजगाद सिंहः। सिंहः निजगाद। कं निजगाद? तं राजानं सः सिंहः तं राजानं निजगाद इति अन्वयः। उक्तवान् अवदत् इति। तत्र ह्येतावता इदं जातं खलु, तन्नाम सिंहः नन्दिनीम् अग्रहीत्, राजा तावत् सिंहं निहन्तुं करं तूणीरं प्रति अनयत्, परन्तु सः अवष्टब्धः सञ्जातः। सः पुनः हृदये सन्तप्तोऽपि जातः। इदानीं तं तथाभूतं तं दिलीपं सिंहः निजगाद, सिंहः अवदत्, सिंहः अब्रवीत्। इदानीं कीदृशः सिंहः, कीदृशः सः राजा, कथञ्च अवदत् इति एते अंशाः अत्र उक्ताः सन्ति। अत्र कीदृशः सः सिंहः? निगृहीतधेनुः सिंहः। प्रथमाविभक्त्यन्तम् अत्र किं वर्तते? निगृहीतधेनुः इति पदं। तत् सिंहस्य विशेषः। द्वितीयविभक्त्यन्तानि पदानि कानि सन्ति इति पश्यन्तु। आर्यगृह्यं मनुवंशकेतुं विस्मितं सिंहोरुसत्त्वम् इति चत्वारि पदानि द्वितीयान्तानि सन्ति। तानि राज्ञः विशेषणानि। तत्र प्रत्येकं पश्यामः। निगृहीतधेनुः सिंहः। निगृहीता धेनुः येन, सः निगृहीतधेनुः येन नन्दिनी निगृहीता, तथा भूतः स सिंहः, सिंहः केसरी। आर्यगृह्यं सिंहोरुसत्त्वम् आत्मवृत्तौ विस्मितं तम् इति। तत्र प्रथमं विशेषणम् आर्यगृह्यम्। आर्यैः गृह्यः, यद्वा आर्याणां गृह्यः उभयथापि वक्तुं शक्यते। एवञ्च आर्याः सज्जनाः तेषां सन्तः, तेषां ग्राह्यः, तेषां पक्ष्यः, यद्वा तेषां सम्मान्यः। एवञ्च अयम् आर्याणां सम्मान्यः, आर्याणाम् अभिमतः, सज्जनानाम् अभिमतः वर्तते। तथा भूतं मनुवंशकेतुं, मनोः वंशस्य केतुः। तत्र केतुः नाम व्यावर्तकः इति अत्र व्याख्यातमस्ति। मनोः वंशस्य व्यावर्तकं, मनुवंशे ये ये राजानः सञ्जाताः तेषां स्थितः अयं वर्तते इति। एवञ्च स्वायम्भुवमनोः वंशस्य ध्वजम् इव स्थितं। केतुः नाम ध्वजः। एवं मनुवंशकेतुं सिंहोरुसत्त्वं, सिंहः इव उरुसत्त्वः, उरुसत्त्वं यस्य सः उरुसत्त्वः महाबलः इत्यर्थः। उरु इत्यस्य अधिकम् इत्यर्थः। सत्त्वं बलम्। एवञ्च उरुसत्त्वं, उरुसत्त्वं यस्य सः उरुसत्त्वः महाबलः। सिंहः इव महाबलः, सिंहः इव उरुसत्त्वः यः, तथा भूतम्। एवञ्च यः सिंहः इव महाबलः तम् आत्मवृत्तौ विस्मितम्। इदानीं सः पुनः कीदृशः वर्तते? पुनरपि सः दिलीपः कीदृशः? विस्मितः। इदानीं कस्मिन्, किमर्थं विस्मितः? आत्मवृत्तौ, आत्मनः वृत्तिः, वृत्तिः नाम स्थितिः। कीदृशी स्थितिः? इदानीं बाहुस्तम्भनरूपा या स्थितिः आत्मनः स्वस्य, एवं खलु, आत्मनः स्वस्य बाहुस्तम्भरूपा या स्थितिः, तस्यां स्थितौ विस्मितं, विस्मितः आश्चर्यवान्, साश्चर्यः इति वा। एवञ्च विस्मितम् आश्चर्यवन्तं तं दिलीपं विस्माययन्, सः पूर्वमेव विस्मितः, इदानीं पुनरपि तं साश्चर्यं कुर्वन्। विस्मित आत्मवृत्तौ विस्मितं विस्माययन् निजगाद। इदानीम् आत्मनः स्तम्भनं अहेतुकं, किञ्चित् स्तम्भनं किमर्थमित्येव सः विस्मितः सञ्जातः। तं विस्माययति पुनः अयं सिंहः। कथं? मनुष्यवाचा विस्माययन्। अयं शब्दः अत्र न वर्तते, अत्र योजनीयः सः शब्दः। मनुष्यवाचा विस्माययन्, मनुष्यस्य इव वाक्, मनुष्यवाक्
यद्वा मनुष्यस्य वाक् मनुष्यवाक् तया मनुष्यवाच मनुष्यस्य वाण्या पुनः विस्माययन् पुनः साश्चर्यं कुर्वन् निजगाद अवदत् सिंहः मनुष्यः इव सम्भाषते इति पुनरपि आश्चर्यं पूर्वमेव विस्मितः पुनः सः विस्मितः यथा भवति तथा करोति एषः सिंहः इति कालिदासस्य आशयः। एवं सिंहः अग्रे वक्ष्यमाणं किञ्चित् सः अब्रवीत् इति कविः ब्रवीति। पुनः अन्वयानुसारम् अर्थः वीक्षताम्। निगृहीतधेनुः सिंहः येन धेनुः नन्दिनी निगृहीता स्वाधीनीकृता तथा भूतः सः सिंहः केसरी आर्यगृह्यं सतां मतं सतां पक्ष्यं यद्वा सज्जनैः सम्मान्यं मनुवंशकेतुं मनुवंशस्य व्यावर्तकम् अथवा मनूनां स्वायम्भुवमनोः वंशस्य ध्वजम् इव स्थितं सिंहोरुसत्वं यः सिंहः इव उरुसत्वः यावदः तम् आत्मवृत्तौ विस्मितं स्वस्य बाहुस्तम्भनरूपायां स्थितौ आश्चर्यवन्तं तं दिलीपं विस्माययन् पुनः साश्चर्यं कुर्वन् मनुष्यवाचा विस्माययन् मनुष्यस्य वाण्या मानुषवाण्या पुनः साश्चर्यं कुर्वन् निजगाद अवदत् इति अन्वयः। अधुना शब्दरूपाणि पश्यामः। तम् इति तच्छब्दस्य पुल्लिङ्गे द्वितीयाविभक्तौ एकवचने रूपम्। आर्यगृह्यम् आर्याणां गृह्यः आर्यगृह्यः तम् आर्यगृह्यम् आर्यैः गृह्यः इत्यपि कर्तुं शक्यते। एते कृत्यप्रत्ययाः इत्युच्यन्ते। तव्यत् तव्य अनीयर् इत्येते त्रयः प्रत्ययाः क्यप् यत् ण्यत् इत्येते त्रयः प्रत्ययाः। तव्यत्तव्यानीयरः सर्वेभ्यः अपि धातुभ्यः भवन्ति। क्यप् यत् ण्यत् एतेषु त्रिषु कश्चित् एकः प्रत्ययः भवति तत् धातोः स्वभावमनुसृत्य। यथा ऋहलोर् ण्यत् इति सूत्रं वर्तते तेन ऋकारान्तः धातुः ण्यत् प्रत्ययं प्राप्नोति। यथा कृ धातुः कार्यम् इति रूपं भवति कृ धातोः ण्यत् प्रत्यये सति। अचो यत् ऋकारान्तात् भिन्नः यः कोऽपि अचुवर्णः अन्ते यस्य धातोः भवति तस्मात् यत् प्रत्ययः। यथा नीन्यप्रापणे धातुः यत् नेयं नेतुं योग्यं नेयं कर्तुं योग्यं कार्यं। यत् ण्यत् इत्यनयोः भेदः अयमस्ति ण्यत् प्रत्यये सति वृद्धिः भवति नित् तत्र अचो ण्यनिति इति सूत्रेण। यत् प्रत्यये सति वृद्धिर्न भवति गुणमात्रं भवति। क्यप् प्रत्यये गुणः वृद्धिश्च निषिद्धः भवति कित्वात्। तदर्थं यद्यपि क्यप् ण्यत् यत् एतेषु त्रिषु प्रत्ययेषु अवशिष्यमाणः अंशः यकारमात्रम्। किञ्च यदि गुणः इष्यते तर्हि यत् क्रियते वृद्धिरिष्यते तर्हि ण्यत् क्रियते। यत्र गुणवृद्धि उभे नेष्येते न इष्येते तत्र क्यप् क्रियते। यथा इदानीं ग्रहधातोः पश्यन्तु एतदस्माकं ग्राह्यम् इति रूपं भवति। एतद् ग्राह्यम् एतद् अग्राह्यं। सः ऋहलोर् ण्यत् इति सूत्रेण ण्यत् प्रत्ययं प्राप्नोति। अत्र गृह्यमिति किमर्थं जातमिति अनन्तरं वदामि। एवम् अन्येषु धातुषु पश्यन्तु एवं एतत् ग्रहीतव्यं ग्रहणीयं सर्वत्र भवति। एतेषु त्रिषु कश्चित् एक एव प्रत्ययः भवति। एतेषां षण्णाम् इदानीं तव्यत्तव्यानीयरः ण्यत् क्यप् यत् इति त्रयः प्रत्ययाः केलिमरिति कश्चित् अपरः प्रत्ययः वर्तते। एतेषां सप्तानां प्रत्ययानां वर्तते कृत्य इति संज्ञा। कृत्यानां कर्तरि वा इति सूत्रेण इदानीम् आर्यैः गृह्यः एवं खलु। आर्याः ग्रहणक्रियायां कर्तारः तस्मात् कर्तरि तृतीया विभक्तिः समुचिता। परन्तु कृत्यानां कर्तरि वा इति सूत्रेण कर्तुः कृत्यप्रत्ययानां प्रयोगे कर्तुः षष्ठी विभक्तिः विकल्पेन भवति। अतः आर्यैः गृह्यः आर्याणां गृह्यः इति रूपद्वयमपि सङ्गच्छते।
इदं पद्यं स्मरन्तु। लोकहितं मम करणीयं, यद्यपि लोकहितं मया करणीयं खलु, मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, लोकहितं मया करणीयं, लोकहितं मम करणीयम्, उभयमपि सङ्गच्छते अनेन कृत्यासूत्रेण। इदानीम् अन्यत् यत् इत्येतेषां प्रत्ययानां विषये पुनः आगच्छामि। अन्ये इदानीं केषाञ्चन धातूनां भवन्तः द्रष्टुं शक्नुवन्ति। स्मृधातुः स्मार्यं ऋकारान्तत्वात् ण्यत् प्रत्ययः भवति। तदेव अन्यः कोऽपि धातुः गृह्यतां। गमधातुः गम्यं गाम्यमिति न भवति। ग्रहवृदृनिश्चिगमश्च इति किञ्चित् सूत्रं तन्न अन्यत् किञ्चित् सूत्रमस्ति। पोरदुपधातु इति सूत्रम् एवं तेन गमधातोः यत् प्रत्ययः भवति गम्यम् इति भवति इति कश्चिदंशः। एवं भवन्तः पश्यन्तु, लभ्यं लाभ्यमिति न भवति, लभ्यमिति भवति, लभ्या लाभ्या इति न भवति, तत्र यत् प्रत्ययः भवति। नो चेत् प्रायेण हलन्तानां धातूनां सर्वेषामपि ण्यत् प्रत्ययः। पवर्गान्तः धातुः तत्रापि अन्त्यवर्णात् पूर्ववर्णः ह्रस्वः अकारः यत्र भवति, लभ धातुः गम धातुः, पवर्गान्तः अन्त्यात् पूर्ववर्णः ह्रस्वः अकारश्च, येषां धातूनां यत् प्रत्ययः भवति इति कश्चिदंशः। ण्यतं बाधित्वा यत् प्रत्ययः प्राप्नोति इति कश्चिदंशः। एवं भवन्तः केषाञ्चित् धातूनाम् एवं रूपाणि पश्यन्तु। नेयं पेयं, पातुं योग्यं पेयं, यत् प्रत्ययः अजन्तत्वात् पाधातुः, यातुं योग्यं येयम्, एवमेव रूपाणि भवन्ति। अन्येषां धातूनाम् एवं भवन्तः तत्र तत् प्रकरणं कृदन्ते कृत्यप्रकरणमिति आदौ वर्तते, तत्र कानिचन सूत्राणि सन्ति, एवं भवति। तेषु अन्यतमं सूत्रं यथा मया इदानीं प्रागुक्तं, यद्यपि ग्रहधातोः ण्यत् प्रत्ययः प्रसजति, ऋहलोर्ण्यत् हलन्ताः धातवः औत्सर्गिकं ण्यत् प्रत्ययं प्राप्नुवन्ति, ग्राह्यं ग्राह्यशब्दोऽपि अत्यन्तं प्रसिद्धः, ग्राह्यम् अग्राह्यं, परन्तु पदास्वैरि बाह्यापक्ष्येषु च इति सूत्रेण पक्ष्यः इति यदा अर्थः भवति, पक्ष्यः नाम पक्षे भवः पक्ष्यः, अयम् एषः मम मत्पक्ष्यः इति वदामः खलु, सः अर्थः यदा विवक्षितः भवति तदानीं ण्यतं बाधित्वा अयं प्रत्ययः भवति, क्यप् प्रत्ययः भवति, पक्षे भवः पक्ष्यः इति। एवञ्च आर्यैः गृह्यते इति आर्यगृह्यः, तन्नाम आर्याणां पक्षे भवः एषः, सर्वदापि अनार्याणां पक्षं न गच्छति, आर्यपक्षमेव गच्छति इति। वस्तुतः सिद्धान्तकौमुद्याम् आर्यगृह्यः इति कालिदासस्य उदाहरणं दत्तमस्ति अस्य सूत्रस्य, भवन्तः द्रष्टुमर्हन्ति। पदास्वैरि बाह्यापक्ष्येषु च इति सूत्रं। येषु अर्थेषु ग्रहधातुः पद अस्वैरि बाह्या पक्ष्य इत्येतेषु चतुर्षु अर्थेषु ग्रहधातुः क्यपं प्राप्नोति, क्यप् प्रत्ययं प्राप्नोति। क्यप् प्रत्यये सति गुणवृद्धि निषिद्धे भवतः, तस्मात् ग्रहधातुः क्यप् प्रत्ययः पुनश्च सम्प्रसारणमपि प्राप्नोति, अतः गृह्य इति भवति। यणस्थाने यणुवर्णानां स्थाने इग्वर्णानां प्राप्तिः सम्प्रसारणमिति कथ्यते, तत्र रेफस्य स्थाने ऋकारस्य प्राप्तिः आर्यगृह्य इति भवतु पर्याप्तम्। एवञ्च आर्याणां गृह्यः आर्यगृह्यः, तम् आर्यगृह्यं। निगृहीतधेनुः, निगृहीता धेनुः येन सः निगृहीतधेनुः। मनुष्यवाच, मनुष्यस्य वाक् मनुष्यवाक्, तया मनुष्यवाचा, चकारान्तस्त्रीलिङ्गशब्दः। मनुवंशकेतुं, मनोः वंशः मनुवंशः, मनुवंशस्य केतुः मनुवंशकेतुः, तं मनुवंशकेतुं। विस्माययन्, वीत्युपसर्गः, श्मिङ् ईषद्धसने इति धातुः, यथा विस्मितः भवति तथा करोति इति खलु, एवञ्च श्मिङ् ईषद्धसने इति धातुः आत्मनेपदी, श्मिङ् ङित्वाद् आत्मनेपदी, स्मयते विस्मयते, विस्मयमानं प्रेरयति विस्माययति इति रूपं भवति। निचश्च इति यद्यपि उभयपदित्वं,
तत्र कश्चन विशेषः अस्ति, तमहं कक्षायां विवृणोमि। विस्मापयते इत्येकं रूपं, विस्माययति इत्यपरं रूपं भवति। अर्थभेदः वर्तते। निजन्तं रूपद्वयं भवति। विपूर्वक श्मिङ् ईषद्धसने इति धातोः निजन्ते रूपद्वयं भवति। तस्य किञ्चित् अर्थभेदः अस्ति। कक्षायां स्मारयन्तु, अहं तत्र वदिष्यामि। विस्मापयते, विस्माययति। अत्र विस्माययति इत्येव स्वीकृतमस्ति। तत्र शत्रुप्रत्यये सति विस्माययन् इति रूपं भवति। विस्मितं विपूर्वक श्मिङ् ईषद्धसने इति धातोः तप्रत्यये रूपं विस्मितम्। आत्मवृत्तौ, आत्मनः वृत्तिः आत्मवृत्तिः, स्याम् आत्मवृत्तौ। सिंहोरुसत्वम्, उरुसत्वं यस्य सः उरुसत्वः। सिंहः इव उरुसत्वः सिंहोरुसत्वः, तं सिंहोरुसत्वम्। लुप्तोपमा अत्र द्रष्टव्यः। लुप्तोपमा अलङ्कारः। सिंहः इव उरुसत्वः सिंहोरुसत्वः इति उपमानानि सामान्यवचनैः इति सूत्रेण समासः। उपमानवाचकं पदं साधारणधर्मवाचकेन शब्देन सह समासं प्राप्नोति। उरुसत्वत्वम् इति साधारणः धर्मः। दिलीपः सिंहसदृशः। किमर्थम्? उरुसत्ववत्वात् इति। उरुसत्वत्वम् इति साधारणः धर्मः। साधारणधर्मवाचकेन शब्देन साकं समासः क्रियते अत्र। भवतु। निजगाद, नि इत्युपसर्गः, जगाद गदव्यक्तायां वाचि इति धातोः लिट्लकारे इदं रूपं जगाद, जगदतुः, जगदुः इति रूपाणि भवन्ति। सिंहः अकारान्तः पुल्लिङ्गः सिंहशब्दः इति रूपाणि भवन्ति। अग्रिमं पद्यं द्रक्ष्यामः। अत्रापि इदं द्रष्टुं शक्नुवन्ति। तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। सिंह सिंह इति पुनरावर्तनं। मनुष्यवाचा मनुवंशकेतुं, मनु मनु इति पुनरावर्तनं। शब्दालङ्कारेपि अयं यत्नं करोति तत्र तत्र। यथा सरसत्वं रसः यथा न भज्येत तथा शब्दालङ्कारेपि कालिदासः प्रतिपदं प्रयतते। विस्माययन् इत्येषः अंशः मल्लिनाथेनापि किञ्चित् व्याख्यातः अस्ति। कक्षायां द्रक्ष्यामः। अधुना अग्रिमं पद्यं। सिंहः किम् अब्रवीत् इति पश्यामः। अलं महीपाल तव श्रमेण प्रयुक्तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलनशक्तिरंहः शिलोच्चये मूर्च्छति मारुतस्य। हे महीपाल, अत्र पदच्छेदः अत्यन्तं सुबोधः। अलं महीपाल तव श्रमेण प्रयुक्तम् अपि अस्त्रम् इतः वृथा स्यात् न पादपोन्मूलनशक्ति रंहः शिलोच्चये मूर्च्छति मारुतस्य। हे महीपाल, हे राजन्, तव श्रमेण अलम्, तव परिश्रमेण अलम् सापि नास्ति। इदानीं किं प्रयासः कृतः खलु तेन बाणम् उद्धर्तुं। इदानीं सिंहः वदति तव परिश्रमः व्यर्थः, श्रमेण साध्यं किमपि नास्ति अत्र। अस्मिन् विषये मद्विषये श्रमेण साध्यं किमपि नास्ति, तद्व्यर्थमेव। तदेव वदति प्रयुक्तमप्यस्त्रमितो वृथा स्यात्। इदानीं त्वया तावत् शरम् अहम् इदानीं शरमुद्धर्तुं न शक्नुवन्नस्मि इति भवतः हृदये सन्तापः वर्तेत। तं सन्तापं भवतः इदानीं तत् फ्रस्ट्रेशन् यदस्ति तत् मुखेन ज्ञातुं शक्यते। तथापि भवान् इदानीं मयि शरं प्रयुङ्क्ते चेदपि तत् सः शरः व्यर्थ एव भविष्यति, सः शरप्रयोगः व्यर्थ एव भविष्यति। अस्त्रम् इतः अस्मिन् मयि, इतः इति यद्यपि किं तसिल् प्रत्ययः पञ्चम्यर्थे प्रयुज्यते, क्वचित्
विभक्त्यन्तरे अन्यस्यां विभक्तौ अपि प्रयुज्यते। अत्र तावत् इतः इति सप्तमी विभक्तिः। इतः अस्मिन् मयि प्रयुक्तम् अपि अस्त्रं प्रयुक्तोऽपि बाणः वृथा स्यात्। किं प्रयुक्तमपि अस्त्रं शस्त्रं वृथा व्यर्थं स्यात्, व्यर्थं भवेत्। किमर्थं तत्र वदति, अर्थान्तरं न्यस्यति। न पादपोन्मूलनशक्तिरंहः शिलोच्चये मूर्च्छति मारुतस्य। तथा हि पादपोन्मूलनशक्तिरंहः, कस्य रंहः? मारुतस्य रंहः। इदानीं मारुतस्य वायोः रंहः, रंहः वेगः। रंहस्यति सकारान्तं प्रातिपदिकं नपुंसकमिदं। रंहः, रंहसि, रंहांसि इति रूपाणि भवन्ति। मारुतस्य रंहः वायोः वेगः। कीदृशः वायोः वेगः? पादपोन्मूलनशक्ति। पादपानाम् उन्मूलनं पादपोन्मूलनं। पादपोन्मूलने शक्तिः यस्य तत् पादपोन्मूलनशक्ति। वायोः वेगः। इदानीं चण्डमारुतः यदा प्रवर्तते तदानीं किं किं पतेत्? गृहाणि पतेयुः, वृक्षाः पतेयुः, एवं खलु? अत्यन्तं चण्डतया आगतोपि वायुः मैक्सिमं वृक्षान् पातयेत्, न तु पर्वतम्। अत्र वदति पादपोन्मूलनशक्ति वायोः रंहः शिलोच्चये न मूर्च्छति। शिलोच्चयः पर्वतः। शिलोच्चये न मूर्च्छति, पर्वते न प्रसरति। सः तन्नाम सर्वस्यापि शक्तेः काचित् सीमा भवति। साधारणः वायुः किमपि पत्रादिकं भवति, तत् इतस्ततः प्रक्षिपेत्, प्रसारयेत्। चण्डमारुतः वृक्षान् पातयेत्, परन्तु ततोप्यधिका शक्तिः चण्डमारुतस्यापि नास्ति। पर्वतानाम् उत्पाटने चण्डमारुतस्य शक्तिः नास्ति। अतः सर्वस्यापि शक्तेः काचित् सीमा भवति। एवं तवापि शक्तिः, तव शक्तिः कीदृशी? अन्यान् प्राणिनः, अन्यान् जन्तून्, मनुष्यान्, राज्ञो वा उत्पाटयितुं, हन्तुं तव सामर्थ्यं, तव शक्तिः समर्था भवेत्, परन्तु माम् उत्पाटयितुं तव शक्तिः समर्था न भविष्यति इत्यभिप्रायः भवति। अनेन अर्थान्तरन्यासेन किं समर्थितं? मयि इदानीम् अत्र किं कृतं? पूर्वार्धेन किम् उक्तं? प्रयुक्तमप्यस्त्रमितो वृथा स्यात्। मयि त्वया प्रयुक्तमस्त्रं वृथा भविष्यति, प्रयुक्तमप्यस्त्रं वृथा भविष्यति। अय्यो, अस्त्रं प्रयुक्तं चेत् तदपि दिलीपः, न तु साधारणः। तेन अस्त्रं प्रयुक्तं चेत् सिंहः हतः भवेदेव खलु। इदानीं कथं तस्य अस्त्रस्य व्यर्थत्वम् इति उक्तः अंशः यः वर्तते सः इदानीं समर्थनीयः। केन? कविना इदानीं समर्थनीयः। उक्तः अर्थः समर्थनसापेक्षः। समर्थयितुं कविः अर्थान्तरं न्यस्यति। न पादपोन्मूलनशक्तिरंहः शिलोचये मूर्च्छति अस्तु, चण्डमारुतः अत्यन्तं प्रबलः, परन्तु चण्डमारुतः वृक्षान् पातयितुमर्हति, न तु पर्वतं। तद्वत् दिलीपस्य सामर्थ्यम् असाधारणं, तथापि तत् सामर्थ्यं अन्यान् राज्ञः, राक्षसान्, प्राणिनः वा पातयितुं, नाशयितुं तत् सामर्थ्यं समर्थं स्यात्, न तु एतं सिंहम् इति अभिप्रायः अत्र व्यक्तो भवति। अस्तु, इदानीं पुनः अन्वयानुसारमर्थं पश्येम। हे महीपाल, हे राजन्, तव श्रमेण अलम्, तव श्रमेण साध्यं किमपि नास्ति, अतः हर तावकं श्रमं, तावकं प्रयासम्। अस्त्रोद्धरण प्रयत्नं, शस्त्रोद्धरण यद्वा किं शरोद्धरणप्रयत्नात् विरम। इतः अस्मिन् मयि प्रयुक्तम् अपि अस्त्रं, कृतप्रयोगम् अपि शस्त्रं वृथा स्यात्, व्यर्थं भवेत्। तथा हि पादपोन्मूलनशक्ति मारुतस्य रंहः, यस्य केवलं वृक्षाणाम् उन्मूलने शक्तिः, तथा भूतं मारुतस्य रंहः वायोः वेगः शिलोच्चये न मूर्च्छति, पर्वते
न प्रसरति मूर्छति इत्यस्य प्रसरति इत्यर्थः ग्राह्यः एवञ्च पर्वतविषये तावत् तथा भूतस्यापि वायोः पर्वतविषये तथा भूतस्यापि चण्डमारुतस्य पर्वतविषये अकिञ्चित् करत्वमेव किमपि कर्तुं न शक्यते वृक्षान् पातयेत् न तु पर्वतम् इत्यर्थः अस्तु अधुना शब्दान् पश्यामः अलम् इति अव्ययम् अलम् इति पर्याप्त्यर्थे वर्तते भूषणार्थेऽपि अस्ति विभिन्नाः अर्थाः सन्ति अत्र तावत् पर्याप्त्यर्थे वर्तते महीपाल महीं पालयति इति महीपालः तव युष्मत् शब्दस्य षष्ठी एकवचने रूपं शमः अकारान्तः पुल्लिङ्गः शमशब्दः शमेण तृतीया एकवचने रूपम् अत्र तव शमेण अलम् इति अत्र शमेण अलम् इत्यत्र तृतीया कथमिति मल्लिनाथो विवृणोति अत्र गम्यमान साधन क्रियापेक्षया शमस्य करणत्वात् तृतीया उक्तञ्च न्यासोद्योते न केवलं श्रूयमाणैव क्रिया निमित्तं करणभावस्य अपि तर्हि गम्यमानापि तत्र इदानीं वाक्ये किमस्ति तव श्रमेण अलम् अर्थः कः तव श्रमेण अपि नास्ति इत्यर्थः एवञ्च अलम् इत्यस्य साध्यं किमपि नास्ति इत्यर्थः भवति एवञ्च अत्र यद्यपि क्रिया नास्ति इति या क्रिया वर्तते सा अत्र वाक्येन श्रूयते परन्तु गम्यते अतः न्यासोद्योते कथ्यते न केवलं श्रूयमाणैव क्रिया करणभावस्य निमित्तम् अपि तर्हि गम्यमानापि यथा भवान् कुतः आगतः ग्रामात् इत्युच्यते नाम कश्चित् पृच्छति भवान् कुतः आगतः अहं वदामि गृहात् इति वदामि अय्यो गृहात् इत्येतावदेव उक्तम् अत्र क्रिया नास्ति चेत् कारकत्वं न भवति कारकत्वं नास्ति चेत् अपादानत्वं नास्ति पञ्चमी कथं प्रयुक्ता एवं खलु क्रिया कारकं नाम किं क्रियान्वयी क्रियाजनकं कारकं क्रिया एव नास्ति मया तावत् गृहात् इत्युक्तं क्रिया एव नास्ति तर्हि कारकत्वं कथम् एवं खलु क्रियान्वयित्वं क्रियाजनकत्वं न कथं क्रियाजनकत्वं नास्ति चेत् अपादानत्वं कथं ग्रामादिति पञ्चमी कथं प्रयुक्ता अपादानत्वाभावे पञ्चमी कथं प्रयुक्ता इति जिज्ञासा उदीयात् तदर्थं ब्रवीति गम्यमानापि क्रिया कारकविभक्तौ प्रयोजिका इदानीं अहं गृहात् इति यदा वदामि तदानीम् अर्थः कः भवान् कुतः आगतः इति प्रश्नः अहं गृहात् इति वदामि अर्थः कः अहं गृहात् आगतः इति सा क्रिया वाक्येन प्रयुक्ता तथापि सा क्रिया गम्या अतः तां क्रियां निमित्तीकृत्य कारकत्वं प्रभवति तद्वदत्रापि साध्यं किमपि नास्ति इति अलम् इत्यस्य साध्यं किमपि नास्ति इति यदा अनुवादः क्रियते तदानीं तत्र क्रिया प्राप्ता सा च क्रिया अत्र गम्यमाना न तु श्रूयमाना अतः गम्यमानां तां क्रियां निमित्तीकृत्य अत्र तृतीयाविभक्तिः प्रयुक्ता इति अत्र अलम् शब्दस्य अर्थान् अपि सङ्गृह्णाति अमरकोशे अर्थाः सङ्गृहीताः सन्ति तद्वचनम् उल्लिखति मल्लिनाथः अलम् भूषणपर्याप्तिशक्तिवारणवाचकम् अलम् भूषणार्थे वर्तते पर्याप्त्यर्थे वर्तते शक्तिवारणं तव श्रमेण अलम् तव वचनेन अलम् शक्तेः वारणम् इति तस्मिन् अर्थेपि अलम् शब्दः वर्तते अलम् मल्लो मल्लाय इत्यत्रापि अयं मल्लः तस्मै मल्लाय अलम् पर्याप्तः तत्र पर्याप्त्यर्थे वर्तते एवं इदम् अस्माभिः तत्र तस्मिन् वाक्ये तावत् अलम् योगे चतुर्थी विभक्तिः अयं मल्लः तस्मै मल्लाय अलम् भीमः दुर्योधनाय अलम् पर्याप्तः तं हन्तुं पर्याप्तः तत्र चतुर्थी विभक्तिः विधायकं सूत्रम् अन्यद्वर्तते अत्र तृतीया विभक्तिः द्रष्टव्या प्रयुक्तं प्रा इत्युपसर्गपूर्वकात् युजिर्योगे इति धातोः क्तप्रत्ययः नपुंसके वर्तते प्रयुक्तम् अपीत्यव्ययम् अस्त्रम् अस्त्रे अस्त्राणि इतः इति सार्वविभक्तिकः कश्चित् तसि प्रत्ययः वर्तते
इतो निषीद अत्र उपविश इति वक्तव्ये इतो निषीदेति विसृष्टबाहुः इति प्रयोगः अस्ति। इतो निषीद, इतः निषीद, इतः उपविश, अत्र उपविश इत्यर्थः। इतः इति सप्तम्यर्थे प्रयुज्यते। इत इतो देवः इति नाटके बहुधा अत्यन्तं प्रसिद्धं वाक्यं नाटकेषु। इत इतो देवः अत्र आगच्छतु अनेन मार्गेण आगच्छतु इति कथनीये इत इतो देवः इति प्रयुज्यते। तदपि तत्रापि तस्य प्रत्ययः सप्तम्यर्थे सार्वविभक्तिकस्तसिः इति रूढिः। वृथा इत्यव्ययं स्यात् असभुवीति धातोः विधिलिङ्गलकारे प्रथमपुरुषे एकवचनं नञ् पादपोन्मूलनशक्ति, पादपानामुन्मूलनं पादपोन्मूलनं, पादपोन्मूलने शक्तिः यस्य तत् पादपोन्मूलनशक्ति। रंहः रंहस्इति सकारान्तं प्रातिपदिकं, रंहः रंहसि रंहांसि इति रूपाणि भवन्ति। शिलोच्चये, शिलोच्चयः पर्वतः। मूर्च्छति धातुः कः इति मूर्च्छा मोहसमुच्छ्राययोः इति सूत्रम् इति धातुः। मूर्च्छा मूलः धातुः मूर्च्छा इति मू इति ह्रस्वः लट्लकारे मूर्च्छति इति रूपं भवति। एवम् अन्यत्रापि मूर्च्छा इत्येव प्रयोगः, मूर्छितः इत्यादिकाः प्रयोगाः। अयं भ्वादिगणे वर्तते। मूर्च्छा इति धातुः मूर्च्छति मूर्च्छति मूर्च्छतः मूर्च्छन्ति, मूर्च्छसि मूर्च्छतः मूर्च्छथ, मूर्च्छामि मूर्च्छावः मूर्च्छामः। मोहः इत्येकः अर्थः, समुच्छ्रायः इति अपरश्च अर्थः। अत्र मूर्च्छति इत्युक्ते प्रसरति इत्यर्थः। मारुतः, मारुतस्य, मरुत् मारुतः इति द्वावपि शब्दौ विद्येते वायु अर्थे। समीर मारुत मरुत् जगत्प्राण समीरणाः इति कोशः। मारुतः, मारुतः अकारः मारुतस्य इति षष्ठी एकवचने रूपम्। अस्तु, एवं पद्यद्वयं व्याख्यातम्। अग्रिमाणि पद्यानि अग्रिमकक्षायां द्रक्ष्यामः। यदि येषु च अत्र उल्लिखितेषु विषयेषु कोऽपि संशयः, कोऽपि संवादो वा आवश्यकः तर्हि कक्षायां द्रष्टुं शक्यते।